विश्वानि देव सवितर्तुरितानि पराशुभ यद्भद्रं तन्न आशुभ। साम्प्रतं सर्वेषां भवताम् अस्मिन् लघुसिद्धान्तकौमुद्याः अभिनवप्रशिक्षणचर्चासत्रे भवतां संस्कृताभिमानिनाम् अथ च छात्राणां जिज्ञासूनां विदुषां हार्दम् अभिनन्दनम्। इदानीं सर्वत्रैव देशे ऑनलाइन पठनपाठनव्यवस्था प्रचलति। यद्यपि विद्वांसः सर्वं जानन्ति, अस्माकं तु तत्र एवं प्रयासः अस्ति यत् अस्माकं यानि शास्त्राणि तेषां शास्त्राणाम् अध्ययनम् अध्यापनं ज्ञानाय भवेत्। यद्यपि साम्प्रतं प्रतियोगितापरीक्षासु तथा भिन्नक्रमः वर्तते, तत्र भिन्नः क्रमः अस्तु तावत् तदनुगुणमपि कर्तव्यं, परं मूलशास्त्रसंरक्षणार्थमपि अस्माकं प्रयासः भवेत्। अस्मिन्नेव क्रमे अस्माकम् एकम् आगच्छति, तत्र पदं निर्जरः। तो निर्जरः, निर्जरशब्दात् निर्गत जरा यस्मात् सः निर्जरः। अत्र जरा इत्यस्य समासे कृते सति जरा इत्यत्र ह्रस्वत्वं जायते, अतः निर्जर इति अस्ति। तो अत्र कृत्तद्धिः समासाश्चेति सूत्रेण प्रातिपदिकसंज्ञायां सत्यां प्रथमा एकवचन विभक्तौ सु आगच्छति। अत्र उकारस्य उपदेशे जनुनासिक इत् इति सूत्रेण इत् संज्ञायां तस्य लोपः इति सूत्रेण लोपे कृते निर्जर स इति। अनन्तरं सस्जुषोरु इति सूत्रेण सकारस्य ऋत्वे तस्य तत्रापि उपदेशे जनुनासिक इति सूत्रेण उकारस्य इत् संज्ञायां तस्य लोपः इति सूत्रेण लोपे कृते सति निर्जर र। तत्र किं भवति? खर्वसानयोः विसर्जनीयः। खर्वसानयोः विसर्जनीयः इति सूत्रेण तत्र रेफस्य विसर्गे कृते निर्जरः इति। अत्र किमस्ति? तत्र पदान्ते अस्ति, यतः अवसाने अवसानसंज्ञा अस्ति पदान्ते, तत्र अवसानत्वात् तत्र रेफस्य विसर्गे कृते निर्जरः इति भवति। अनन्तरम् आगच्छति निर्जरसौ। अत्र एवं चिन्तनमस्ति, जराया जरसन्यतरस्याम् इति सूत्रम् आगच्छति। निर्जर औ, निर्जर शब्दात् प्रातिपदिकात् द्विवचन प्रथमा द्विवचन विवक्षायाम् औ इति विभक्तिः। तो निर्जर निर्जर औ एक शेष स्वरूपाणाम् एक शेष एक विभक्तौ इत्यनेन एक शेषे कृते निर्जर औ। अत्र किमस्ति? अत्र एवं चिन्तनीयमस्ति, यतोहि निर्जर शब्दस्ति, तत्र किम् आगच्छति? तत्र एवं जरायाः जरसन्यतरस्यां सूत्रम् आगच्छति। तो जरा शब्दस्य जरायाः जरस्, तो जरायाः इति षष्ठ्यन्तं, जरस् इति प्रथमान्तम्, अन्यतरस्याम् इति सप्तम्यन्तं, त्रिपदमिदं सूत्रम्। तो जरायाः जरस् भवति, जरास्थाने जरस् भवति। अत्र तो निर्जर इति अस्ति, निर्जर इति अस्ति। तर्हि कथं भवेत्? अस्य सूत्रस्य अर्थः अजादौ विभक्तौ परतः जरायाः स्थाने जरस् इति आदेशः भवति अन्यतरस्याम्, अर्थात् विकल्पेन। तो जरायाः स्थाने जरास्थाने जरस् भवति। तो जरा अत्र निर्जर अस्ति, अत्र तो जरा अस्त्येव न, अत्र कथं भविष्यति इति चिन्तनीयम्। तर्हि अजादौ विभक्तौ परतः एतत् कार्यं भवति। विभक्तयः अस्माकं अजादयः कति सन्ति? काः अजादयः? का हलादयः? तो अजादि हलादि प्रकरणे सामान्यतया अस्माकं विभक्तयः यदि सप्त विभक्तयः वयं
सप्तविभक्तीनां परिगणनं कुर्मः तर्हि तत्र एकविंशति भवन्ति आहत्य। एकवचनं, द्विवचनं, बहुवचनं, 7, 21 एवं भवति। तो सप्त विभक्तयः तत्र एकत्र तिस्रः सन्ति, तो एकविंशति विभक्तयः। तर्हि तत्र किमस्ति, त्रयोदश विभक्तयस्तु अजादि विभक्तयः। अजादयः त्रयोदश सन्ति तासु, अष्टौ च सन्ति हलादयः। तो अजादीनां परतः अजादयः विभक्तयः यदा परतः भवन्ति, प्रकृतिः भवति, प्रकृतेः परतः अजादयः विभक्ति भवन्ति, तदा एव जरायाः स्थाने जरसादेशः भविष्यति। यतोहि साक्षादेव उक्तम् अजादौ विभक्तौ। तो अजादौ विभक्तौ अस्ति तर्हि औ आगतं, तो निर्जर औ अस्ति। जरायाः जरस्थाने जरास्थाने जरसादेशः कथं भवेत्? अत्र एषा विचिकित्सा, तत्र परिभाषा आगच्छति। पदांगाधिकारे तस्य च तदन्तस्य च। पदांगाधिकारे, पद और अंग के अधिकार में जो भी है उसको और तदंत को सर्व किं भविष्यति, तत्र जरस या आदेशः, तस्य आदेशस्य प्राप्तिः संपूर्णस्य, अथवा यह तत्र पदांगाधिकारे तस्य च तदन्तस्य च। तो पदांगाधिकारे यस्य परिगणनमस्ति, यह पदांगाधिकारे आगच्छति, तत्र किं भविष्यति, तस्य तदन्तस्य च स्थाने आदेशः भविष्यति। अनेन प्रकारेण तत्र समस्त निर्जर इति स्थाने पदांगाधिकारे तस्य च तदन्तस्य च। तो अनेन किं भवति, एषा परिभाषा आगच्छति। पद और अंग के अधिकार में पदस्य अंगस्य अधिकारे ये आदेशाः या येषाम् आदेशानां विधानं क्रियते, तो तत्र जिस समुदाय को या जिस अंत को, जिसको आदेश जब किए जाएं या जिस शब्द को आदेश किए जाएं, वो अंत में होगा। इस प्रकार से ये पदांगाधिकारे तस्य च तदन्तस्य च, वो जिसको पद के या अंग के अधिकार में उस पद से या अंग से, जो अर्थात वो है प्रकृति जिसकी, उसको ऐसा जो पद और अंग के अधिकार में जो आ रहा है, उसके स्थान में जो आदेश जिसको किया गया हो या जिसका विधान किया गया है, उसके अपने और जिस समुदाय के अंत में हो वह हो, उस समुदाय के भी स्थान में आदेश होता है। तो समुदाय के स्थान में आदेश भवेत्। तो इस सूत्र में आदेश जरा शब्द के स्थान में। तो पदांगाधिकारे तस्य च तदन्तस्य च, तो जरा के स्थान में कहा गया है, वह अकेले जरा शब्द को भी होगा, और जरा शब्द जिसके अंत में होगा, ऐसे निर्जर शब्द के स्थान में भी। न पदांगाधिकारे, पद और अंग के अधिकार में जिसका विधान किया जाए वह कार्य उसको होगा, तो जरा को तो होगा ही, लेकिन तदन्तस्य च, जरा है अंत में जिसके, ऐसा जो तदंत निर्जर, तो उसके स्थान में भी हो, इसने विधान कर दिया। पद और अंग के अधिकार में जिसका विधान किया जाए वह उसको होगा और तदंत को भी होगा। अब यहां घटित करिए आप, जराया जरसन्य तरस्याम, यहाँ निर्जर शब्द है, तो यहाँ अत्र पद और अंग, तो अत्र अंगाधिकारे अस्ति, तो अंगाधिकारे अस्ति, तो अंगाधिकार में जिसका विधान किया जाए, जिस आदेश का विधान किया जाए, वह आदेश उसको होगा, अर्थात जरा के स्थान में तो होगा ही, लेकिन तदंत को भी होगा। अर्थ है यदि निर्जर है तो संपूर्ण निर्जर के स्थान में वह आदेश प्राप्त हुआ। यह इस पदांगाधिकारे तस्य च तदन्तस्य च, इस परिभाषा ने नियम किया। तो इसने नियम किया, तो भाई
आगे बात आती है, यद्यपि अलोन किमस्ति तत्र आ, आ, जो अंत्य अल अनेकाल सित सर्वस्य इति सूत्रमपि अस्ति। अनेकाल और सित जो आदेश वो संपूर्ण के स्थान में होते, तो जरा जो अनेकाल है इसलिए उसके जरा जो जरस आदेश है वो अनेकाल है, अनेकालत्वात् संपूर्ण के स्थान में होगा, ये भी बात है। तो पदांगाधिकारे तस्य च तदन्तस्य च, यहाँ ये नियम अत्र एवं निश्चितम अनेन अनया परिभाषया तस्य तत्र च अनेकालसित सर्वस्य इति परिभाषा सूत्र बलेन समग्र निर्जर स्थाने जरस आदेशस्य प्राप्तिः। तत्र अनन्तरं एका पुनः परिभाषा आगच्छति, सा परिभाषा अस्ति निर्दिश्यमानस्य आदेशा भवन्ति। तत्र किमुक्तं, निर्दिश्यमानस्य आदेशाः भवन्ति। आदेश निर्दिश्यमान के स्थान में ही होगा। तो सूत्रमस्ति जरा या जरसन्यतरस्याम, तो निर्दिश्यमान क्या है? जरा। तो जरा के स्थान में ही जरस होगा, अर्थात निर्जर के स्थान में नहीं होगा, इसने ये नियम कर दिया। तो कहते हैं भाई तो निर्दिश्यमान तो जरा है, यहाँ निर्जर में तो जरा भी नहीं, जर है। तो पुनः परिभाषा आगच्छति एक देश विकृतम अनन्यवत्, एक देश विकृतम अनन्यवत्। तो यदि छिन्ने पुच्छे सुनी न अश्वो न च गर्दभः, यदि कहते हैं जरा में से यदि ह्रस्वत्वेन तत्र ह्रस्वत्वे कृते जर इति अवशिष्यते तर्हि जरा संबंधी एव वर्तते। जिस प्रकार से लोक में उदाहरण दिया, यदि कुत्ते की पूंछ काट दी जाए तो वो घोड़ा या गधा नहीं हो जाएगा, कुत्ता ही रहेगा। इसलिए जरा में यदि समासत्वेन तत्र प्रक्रियावसात् ह्रस्वत्वं जातं जर इति अवशिष्टं तर्हि जरावदेव व्यवहारः तत्र भविष्यति। अतः एकदेश विकृतम् अनन्यवत् इति परिभाषा बलेन निर्जर इत्यत्र जर स्थाने जरस आदेशे कृते निर्जरस इति जाते निर्जरस औ अस्ति एव वर्ण सम्मेलने निर्जरसौ इति रूपं सिद्धम्। अनेनैव प्रकारेण निर्जरसः निर्जर शब्दात् प्रातिपदिकात् प्रथमा बहुवचन विवक्षायां जस इति कृते, तो निर्जर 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 जस स्वरूपाणाम एक शेष एक विभक्तौ इति सूत्रेण एक शेष कृते निर्जरस अस तत्र किमस्ति वर्ण सम्मेलने निर्जर निर्जर अस्ति न, तत्र पुनः सूत्रमागच्छति जराया जरसन्यतरस्याम, जरायाः जरा स्थाने जरस आदेशः भवति तर्हि अजादि विभक्ति परतः असपि अजादि अस्ति, सस् इत्यत्र जस् इत्यत्र अनुबंध लोपे कृते अस एव अवशिष्यते। अनन्तरं जराया जरसन्यतरस्याम इति सूत्रेण निर्जर इत्यत्र जरा शब्द स्थाने अजादि विभक्ति परतः जरस आदेशे कृते निर्जरस अस इति अस्ति। वर्ण सम्मेलने निर्जरसस् सस्य सस्जुसोरु इत्यनेन ऋत्वे खरवशानयो विसर्जनीय इत्यनेन विसर्गे कृते निर्जरसः इति रूपं सिद्ध्यति। नोचेत् विकल्पेन जराया स्थाने जरस भवति, यदि तथा न भविष्यति चेत् पुंवत् रूपाणि रामवत् शेषा रामवत् अन्यानि रूपाणि चलिष्यन्ति। और पक्षे हलादौ च रामवत्, और जहां हलादि विभक्ति अर्थात 8 जगह हलादि विभक्तिषु परतः हलादि विभक्तौ रामवत् एव रूपाणि भविष्यन्ति, तत्र जरस् न भविष्यति। अजादि यत्र अजादयः यत्र विभक्तयः भविष्यन्ति 13 रूपाणि जरस् शब्द जरा स्थाने जरस आदेशो भविष्यति, अतः तत्र भिन्नता भविष्यति। और यत्र 8 विभक्तयः हलादि अस्ति सन्ति हलादयः सन्ति तत्र रामवत् एव रूपं भविष्यति। और पक्षे च यदा जरस न भवति तदा सर्वमेव रामवत् भविष्यति। अनेन निर्जर शब्दस्य रूपाणि पश्यन्तु, निर्जरः निर्जरसौ निर्जरौ निर्जरसः और निर्जरम और
संबोधने हे निर्जर, हे निर्जरस, हे हे निर्जरसौ, हे निर्जराः, हे निर्जरसाः, हे निर्जरस। द्वितीयायाम हे निर्जर, द्वितीया विभक्तौ भविष्यति निर्जरसम और निर्जरम, निर्जरसौ और निर्जरौ, निर्जरसः और निर्जरान। अनेनैव प्रकारेण तृतीया विभक्तौ निर्जरसा, निर्जरेण, निर्जराभ्याम और निर्जरैः। चतुर्थी विभक्तौ निर्जरसे, नोचेत न भविष्यति जरस्तु निर्जराय, निर्जराभ्याम, निर्जरेभ्यः, निर्जरसः, निर्जरात्। पंचमी विभक्तौ निर्जराभ्याम, निर्जरेभ्यः। षष्ठी विभक्तौ निर्जरसः, निर्जरसोः, निर्जरसः और पक्षे किं भविष्यति निर्जरस्य, निर्जरसोः और पक्षे निर्जरयोः, निर्जरसाम और निर्जराणाम। सप्तमी विभक्तौ निर्जरसि, पक्षे निर्जरे और निर्जरसोः, पक्षे निर्जरयोः। सप्तमी बहुवचने निर्जरेषु। अनेनैव प्रकारेण निर्जर शब्दस्य रूपाणि भविष्यन्ति। अग्रे आगच्छति तत्र विश्वपा, विश्वपाः, विश्वं पातीति विश्वपाः, विश्व का पालन करने वाले। तो विश्वपाः इत्यत्र किं भविष्यति? विश्वं पातीति विश्वपा कृतद्धिः समासाश्चेति सूत्रेण प्रातिपदिक संज्ञायां सत्यां तथा प्रथमा एकवचन विवक्षायां सु विश्वपा सु उकारस्य उपदेशे जनुनासिक इति सूत्रेण संज्ञायां तथा च तस्य लोपः इति सूत्रेण लोपे कृते। तो विश्वपा स सस्जुषोरु इत्यनेन ऋत्वे अनन्तरं तस्य खर्वशानयो विसर्जनीया इति सूत्रेण विसर्गे कृते विश्वपाः इति रूपम्। अनेन प्रकारेण सूत्रम् आगच्छति दीर्घाज्यसि च। किं सूत्रम्? इदानीम् अस्माभिः प्रयोगसिद्धि विश्वपाः विश्वपौ, विश्वपाः विश्वपौ। अनेन प्रकारेण विश्वपाः। इदानीं विश्वपौ कथं भविष्यति? विश्वपा शब्दमस्ति अर्थवदधातुर कृतद्धिः समासाश्चेति सूत्रेण प्रातिपदिक संज्ञायां सत्यां प्रथमा द्विवचन विवक्षायां औ। तो विश्वपा विश्वपा औ स्वरूपाणाम् एक शेष एक विभक्तौ इति सूत्रेण एक शेषे कृते विश्वपा औ। अत्र किं भविष्यति? तो विश्वपा औ अत्र सूत्रम् आगच्छति दीर्घाज्यसि च। अत्र पूर्वसवर्ण दीर्घे प्राप्ते विश्वपा औ प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्ण दीर्घे प्राप्ते। तो विश्वपा औ इत्यत्र किं भविष्यति? पूर्वसवर्ण दीर्घ भवति चेत् विश्वपा इत्यत्र आकारान्तम् अस्ति तद्वदेव भविष्यति, औ इत्यस्य न भविष्यति। परं सूत्रम् आगच्छति दीर्घाज्यसि च। किमस्ति सूत्रम्? दीर्घाज्यसि च। दीर्घात् इति पंचम्यन्तम्, जसि इति सप्तम्यन्तम्, च इति अव्ययपदं, त्रिपदमिदं सूत्रम्। तो दीर्घात् अस्य सूत्रस्य अर्थः अस्ति दीर्घ से परे जो जस्। तो विश्वपा इति दीर्घमस्ति, दीर्घाकारः। तो विश्वपा से परे जो जस् अथवा इचि प्रत्याहार हो आदि में, इच प्रत्याहारी, इच प्रत्याहारी वर्ण हो आदि में जिसके ऐसा कोई प्रत्यय। तो इच में कितने आते हैं? ई उ री लरी ए ओ ऐ औ, औपि आगच्छति। अतः विश्वपा औ अत्र इचि परता अस्ति। तो दीर्घ से अस्य सूत्रस्य अर्थः अस्ति यदि दीर्घात् परम इचि अथवा जसि जस् प्रत्ययः भवति चेत् पूर्वसवर्ण दीर्घो न भविष्यति, पूर्वसवर्ण दीर्घ का निषेध हो जाएगा। अतः विश्वपा औ इति अस्ति। तो प्रथमैव पूर्वसवर्ण इत्यनेन पूर्वसवर्ण दीर्घे प्राप्ते दीर्घात् जसि च इति सूत्रेण निषेधे कृते
पुनः किं भविष्यति तत्र सामान्यमेव विश्वपा औ अस्ति वृद्धिरेचि इति सूत्रेण वृद्धौ वृद्धि कृते विश्वपौ इति रूपं सिद्ध्यति। वृद्धिरेचि इति सूत्रेण वृद्धि भविष्यति विश्वपौ। इदानीं किं करणीयम्? अग्रे विश्वपौ पुनः विश्वपाः तथैव अस्ति। विश्वपा जस् विश्वपा शब्दस्य कृतद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञायां सत्यां प्रथमा बहुवचन विवक्षायां जस् तो विश्वपा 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 जस् स्वरूपाणाम एक शेष एक विभक्त इत्यनेन एक शेषे कृते विश्वपा जस् अनुबंध लोपे अर्थात चूटु इत्यनेन जकारस्य इत्संज्ञा तस्य लोपा इति सूत्रेण लोपे कृते तो विश्वपा अस् इति अस्ति। अत्र किं भविष्यति? अत्रापि प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्ण दीर्घे प्राप्ते परं जस् दीर्घात् जसि च इति सूत्रेण तस्य निषेधे कृते अत्र किं भविष्यति? विश्वपा अस् अस्ति अतः अत्र अकस्सवर्णे दीर्घः इति सूत्रेण दीर्घे कृते अथवा अत्र एवमपि अस्ति प्रथमयोः पूर्वसवर्णः तो विश्वपा जस् इति अस्ति दीर्घा जसि इचि च परे पूर्वसवर्ण दीर्घो न स्यात्। तो जसि परतः तो अतः जसि परतः अपि पूर्वसवर्ण दीर्घः कथं भवेत्? दीर्घा जसि अस्ति अतः अकस्सवर्णे दीर्घा इति सूत्रेण पूर्व सवर्ण दीर्घे कृते तो किं भविष्यति? विश्वपा विश्वपास् और सकारस्य ऋत्वे विसर्गे कृते विश्वपाः। अनेनैव प्रकारेण हे विश्वपाः संबोधने हे विश्वपा अत्र किमस्ति? सु आगमिष्यति तस्य संबुद्धि संज्ञायां तत्र एङ् ह्रस्वात् संबुद्धे इत्यस्य प्राप्ति एव नास्ति, एङन्तं नास्ति, ह्रस्वान्तं नास्ति अतः अत्रापि सस्सलोपो तत्र न भविष्यति। सस्य ऋत्वे विसर्गे कृते हे विश्वपाः विश्वपाम् तथैव भविष्यति। विश्वपा शब्दस्ति प्रातिपदिक संज्ञायां सत्यां द्वितीय एकवचन विवक्षायां अमि आगमिष्यति। अनुबंध लोपे कृते अमि इकारस्य तत्र उपदेशे जनुनासिक इत् इति सूत्रेण संज्ञायां तस्य लोपा इति सूत्रेण लोपे कृते तो विश्वपा और अमि पूर्वा इति सूत्रेण पूर्वरूपे विश्वपाम् इति भवति। विश्वपौ पूर्वदेव भविष्यति विश्वपा औ अस्ति अत्र प्रथमयो पूर्वसवर्ण इति सूत्रेण पूर्वसवर्ण दीर्घे प्राप्ते दीर्घात् जसि च इत्यनेन निषेधे पुनः वृद्धिरेचि इति सूत्रेण वृद्धौ विश्वपौ इति रूपं सिद्ध्यति। इतः परम् आगच्छति सुडनपुंसकस्य। इदानीम् अस्माभिः किं करणीयम्? विश्वपः इति रूपं साधनीयम्। किं रूपं? विश्वपः। तो विश्वपः इति कथं भविष्यति इति चिन्तनीयम्। यतोहि पूर्वं तो विश्वपा शब्दात् कृतद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञायां प्रातिपदिक संज्ञा अनन्तरं तत्र प्रथमा द्वितीया बहुवचन विवक्षायां द्वितीया बहुवचन विवक्षायां किं भविष्यति? औट् सस् तो सस् विभक्ति आगता तो विश्वपा सस् लस क्व तद्धिते इत्यनेन प्रत्ययादि शकारस्य तत्र किं भवति? इत्संज्ञा तस्य लोपा इति सूत्रेण लोपे कृते तो विश्वपा अस् इति अस्ति। इदानीं किं करणीयम्? अत्र सूत्रम् आगच्छति सुडनपुंसकस्य स्वादिपञ्चनानि सुट् इति प्रथमान्तम् अनपुंसकस्य नपुंसकस्य इति अनपुंसकस्य अर्थात नपुंसक लिंग को छोड़कर जो सु औ जस अम औट ये 5 स्वादि पंचवचनानि सु औ जस अम औट इत्येतेषां विभक्ति इत्येतासां विभक्तीनां सु औ जस अम औट इति
पंच विभक्तीनां सर्वनाम स्थान संज्ञा भवति परम कुत्र नपुंसकलिंगम विहाय अर्थात नपुंसकलिंगे न भवति। अस्तु स्वादिष्व सर्वनाम स्थाने एतत् सूत्रमस्ति अत्र अस्ति स्वादिषु इति सप्तम्यन्तम् असर्वनाम स्थाने इति सप्तम्यन्तम्। तो स्वादिषु कप प्रत्ययावधिषु स्वादिषु असर्वनाम स्थानेषु पूर्वं पदं स्यात्। तो अत्र कप प्रत्ययावधि सर्वनाम स्थान संज्ञक प्रत्ययों को छोड़कर सु से लेकर कप प्रत्यय पर्यंत प्रत्ययों के परे रहते पूर्व की पद संज्ञा होगी। स्वादिष्व सर्वनाम स्थाने एतत् पद संज्ञा विधायकम सूत्रम। अस्य अर्थः अस्ति कप प्रत्ययावधि सु से लेकर कप प्रत्यय की पर्यंत। तो सु प्रत्यय का मतलब है स्वौजस मऊट अर्थात चतुर्थ अध्याय के प्रथम पाद के दूसरे अध्याय प्रथम पाद का द्वितीय सूत्र है। चतुर्थ अध्याय के प्रथम पाद का दूसरा सूत्र है स्वौजस मऊट। तो और उरप प्रवृत्तिभ्या कप ये पांचवें अध्याय के चतुर्थ पाद का 151वां सूत्र है। तो सौजस मौट इत्यतः उरप प्रवृत्तिभ्या कप इति सूत्रम यावत् ये प्रत्ययाः तेषां पूर्वं यत् पदं भवति या सब पूर्वं यः शब्दः भवति पूर्वं या प्रकृतिः भवति सा प्रकृतिः पद संज्ञां लभते। पद संज्ञा तस्य प्रकृतेः पदस्य शब्दस्य वा भवति पद संज्ञा भवति तस्य शब्दस्य पद संज्ञानेन क्रियते। तो अब किमस्ति अत्र विश्वपा अस् अस्ति अत्र अस्माकं किमस्ति विश्वपा सस् अनुबंधलोपे करते विश्वपा अस्। तो सस जो है वो सर्वनाम स्थान संज्ञक से भिन्न है। सु स्वादि पंचवचनानि सु औ जस् अम औट एतेषां सर्वनाम स्थान संज्ञा। तो स्वादिषु असर्वनाम स्थानेषु सु से लेकर के कप प्रत्यय पर्यंत जो सर्वनाम स्थान संज्ञा से भिन्न प्रत्यय परे हो तो उनसे पूर्व जो प्रकृति है उसकी पद संज्ञा होती है। तो विश्वपा सस तो सस जो है कप सर्वनाम स्थान संज्ञक से भिन्न है। तो और कप प्रत्यय की अवधि में वो सु से कप प्रत्यय की अवधि पर्यंत आ रहा है उस अवधि में है। अतः तस्मात् पूर्वम या प्रकृति ही स पद संज्ञां भजते। तो विश्वपा इति पद संज्ञा प्राप्यते। अत्र सूत्रम पुनः आगच्छति। तो विश्वपा की पद संज्ञा प्राप्ति प्राप्तौ सत्यां तत्र पुनः सूत्रम आगच्छति यचि भम। किम सूत्रमस्ति यचि भम। तो विश्वपा अस् इत्यत्र पद संज्ञा प्राप्तौ सत्यां सूत्रम आगच्छति यचि भम। अस्य अर्थः अस्ति यचि भम इति सूत्रम यचि इति सप्तम्यन्तं भम इति तो यचि भम भम इति प्रथमान्तं। यचि किमस्ति अत्र चिन्तनीयं या च अच् तस्मिन् या च अच् यच और तस्मिन् यचि। तो या और अच दो का अर्थ है यहाँ यचि में। या च अच् अच और तस्मिन् यचि। तो यचि इति सप्तम्यन्तं भम इति प्रथमान्तं। अस्य अर्थः भवति यादिषु अजादिषु। यकारादि प्रत्यय परे होने पर और अजादि प्रत्यय परे होने पर और कप प्रत्ययावधिषु और कप प्रत्यय पर्यंत और स्वादिषु असर्वनाम स्थानेषु सुआदि जो प्रत्यय हैं और वो सर्वनाम स्थान संज्ञक से भिन्न होने पर जो पूर्व है अर्थात जो प्रकृति है उसकी पद संज्ञा करने उसकी भा संज्ञा होती है। यचिभम इति सूत्रेण भा संज्ञा विधीयते। तो यकारादि तो सर्वनाम स्थान संज्ञक प्रत्ययों को छोड़कर सु से लेकर कप प्रत्यय पर्यंत यकारादि और अजादि प्रत्यय परे रहते पूर्व की भ संज्ञा होती है। तो भ संज्ञा विधायकम एतत् सूत्रम अस्ति। तो अनेन अत्र विश्वपा अस् अस्ति विश्वपा सस्
तो सर्वनाम स्थान से भिन्न है। यादि और अजादि, तो अजादि है अस, कप प्रत्यय पर्यंत प्रत्ययों में से निर्धारित है, इसलिए यहाँ भा संज्ञा भी प्राप्त है। तो स्वादिस्व सर्वनाम स्थाने से विश्वपा अस, यहाँ विश्वपा की पद संज्ञा प्राप्त थी, और यचिभम से भा संज्ञा भी प्राप्त है। क्या किया जाए ऐसे में, किम करवाणी? तो सूत्रम आगच्छति, नियमः अस्ति पाणिनेः एषा प्रक्रिया भवति। सा प्रक्रिया अस्ति आकडारादेका संज्ञा। आकडारादेका संज्ञा, अस्य सूत्रस्य अर्थः अस्ति आ इति अव्ययम् और कडारात् इति पंचम्यन्तम्, एका इति प्रथमान्तम्, संज्ञा इत्यपि प्रथमान्तम्। अर्थात यहाँ से, अर्थात पहले अध्याय से और चौथे पाद के प्रारंभ से आगे कडारा कर्मधारय, अर्थात दूसरे अध्याय के दूसरे पाद का 38वां अष्टत्रिंशत्तमं सूत्रमस्ति कडाराः कर्मधारये। इस सूत्र से पूर्व तक अष्टाध्यायी के क्रम से एक ही संज्ञा हो, दो ना हो, एकस्याः एव संज्ञायाः विधानम् अनेन निर्धारितम्। तो आकडारादेका संज्ञा, तो अत्र किमस्ति? आकडारादेका इतः पूर्वमेव अस्माकम् अस्य अवधौ एव अस्माकं प्रत्ययः सस् अस्ति, स्वादयः सन्ति। तर्हि अत्र संज्ञाद्वयं, द्वयोः संज्ञयोः तत्र समानम् एकदा समानकाले उपस्थितिः अस्ति। तर्हि अनेन कथितम् आकडारादेका संज्ञा, कडारा कर्मधारयः इति सूत्रं यावत् ये प्रत्ययाः तेषु परतः ततः तयोः तेषां या प्रकृतिः तस्य प्रकृतेः एका एव संज्ञा भविष्यति, न तु संज्ञा द्वे संज्ञे भवतः। तर्हि अत्र परं का भवेत्? अत्रापि इतौ ऊर्ध्वं कडाराः कर्मधारय इत्यतः प्राग् एकस्यैव संज्ञा गेया, परं का संज्ञा भवेत् इति तु निर्धारणं न कृतं। तो कथितं तत्र या परा अनवकाशा च, या संज्ञा परा और अनवकाशा। तो तर्हि एवं अत्र चिन्तनीयं पर संज्ञा का, तो यचिभम इति परम शास्त्रम अस्ति, पूर्वम अस्ति स्वादिस्व सर्वनाम स्थाने, स्वादिस्व सर्वनाम स्थाने इति सूत्रमस्ति प्रथम अध्यायस्य चतुर्थ पादस्य सप्तदशं सूत्रम्, और यचिभम इति अस्ति प्रथम अध्यायस्य चतुर्थ पादस्य अष्टादश सूत्रम्, अतः परम अस्ति यचिभम। तो या परा अनवकाशा च, यत्र यत्र भासंज्ञायाः प्राप्तिः तत्र तत्र पदसंज्ञायाः प्राप्ति, अतः पदसंज्ञा प्रभावात् भासंज्ञा तो कुत्रापि न भविष्यति, अतः अनवकाशापि अस्ति। अतः एष निर्णयः जातः यत् या परा अनवकाशा च, तो परम यदस्ति तो परम अस्ति यचिभम इति सूत्रम्, अतः यचिभम इति सूत्रेण अनवकाशमपि अस्ति। यत्र यत्र भासंज्ञायाः प्राप्ति तत्र स्वयमेव पदसंज्ञा सर्वत्र, अर्थात पदसंज्ञा व्यापकत्वेन अस्ति और भासंज्ञा व्याप्यत्वेन अस्ति, अतः व्याप्य व्यापक भावः अपि अस्ति। अतः सर्वत्रैव पदसंज्ञायाः साम्राज्यमस्ति, अतः भासंज्ञायाः प्रयोजनमेव निष्फलं भवेत्। अतः या परा अनवकाशा च, तो जो अनवकाश है अर्थात और कहीं प्रवृत्ति ही नहीं हो सकती है, तो अतः इसकी कहीं तो प्रवृत्ति हो, अतः अनवकाशत्वात् एषा संज्ञा तत्र भासंज्ञायाः विधानं कृतम्। और भासंज्ञायाः लाभः कः? विश्वपा अस् इति अस्ति, तो आतो धातोः इति सूत्रम् आगच्छति। किं सूत्रम्? आतो धातोः, तो आतः इति षष्ट्यन्तम्, धातोः इत्यपि षष्ट्यन्तम्, तो आकारान्तो यो धातुः, तो आकारान्त धातुः कः? आकारान्त धातुः पा,
विश्वम्पातीति विश्वपा आकारांत धातु पा तदन्तस्य भस्य अंगस्य। तो अब इदानीं विश्वपा इत्यस्य भासंज्ञा जाता। तो भासंज्ञक जो आकारांत भासंज्ञक जो प्रकृति आकारांतो यो धातु तदन्तस्य भस्य। तो तदंत आकारांत धातु है जिसके अंत में ऐसा क्या विश्वपा। तो तदंतस्य भस्य तो विश्वपा भासंज्ञक है, तो उसके अंग का लोप होता है। तो अंग का जो लोप होगा तो अलोन्त्यस्य सूत्र के विधान से अंतिम अल का ही लोप होगा। तो अंतिम अल का जब लोप होगा तो विश्वपा में आकार का लोप होने के बाद विश्वप अस का आ मिल जाएगा विश्वप। विश्वप में पकारांत बच गया विश्वप। तर्हि अत्र अकार सम्मेलने विश्वपस् सस्य ऋत्वे विसर्गे विश्वपः इति रूपं भवति। अनेनैव प्रकारेण विश्वपा। तो विश्वपा इत्यत्र सु औजस् अम औसस् टा विश्वपा शब्दस्य प्रातिपदिक संज्ञायां सत्यां तृतीय एकवचन विवक्षायां टा इति विभक्ति। टा अनुबंध लोपे चु टु इति सूत्रेण प्रत्ययादौ यः चवर्गः टवर्गः तस्य लोपः तस्य इत् संज्ञा भवति और इत् संज्ञायां तस्यां तस्य लोपः इति सूत्रेण लोपे कृते। तो किम् अवशिष्यते तत्र आ विश्वपा आ। अत्र किं भवति अत्र सामान्य रूपेण अकस्सवर्णे दीर्घ इति सूत्रेण दीर्घे कृते तो विश्वपा इति एव अवशिष्यते। अनेन प्रकारेण नो चेत् इदानीम् अवधेयमस्ति अत्र विश्वपा और टा अनुबंध लोपे कृते विश्वपा आ अस्ति। अत्र किं भविष्यति विश्वपा इत्यस्य भासंज्ञा भविष्यति और भासंज्ञा प्रभावात् आतो धातो इति सूत्रेण विश्वपा आ इति अस्ति न। विश्वपा पकारान्त यः आकारः आकारांतो यो धातुः आकारांत धातु पा धातुः तदन्तस्य तदन्तं किं विश्वपा इत्यत्र भासंज्ञा प्रभावात् यत्र अंगस्य अर्थात आकारस्य अत्र अंगस्य लोपः और अंतिम अंगस्य भविष्यति अलोन्त्यस्य इति सूत्र प्रभावात् विश्वप इति अवशिष्यते आकारस्य लोपे कृते। और टा इत्यत्र आ अस्ति तत्र वर्ण सम्मेलने एव जातम्। अत्र आ विश्वपा इत्यत्र आकारस्य लोपः भविष्यति आतो धातो इति सूत्रेण। यत्र भासंज्ञा भविष्यति तत्र भविष्यति। लेकिन भासंज्ञा कुत्र भवति यादिषु अजादिषु अन्यत्र न भविष्यति इत्यपि ध्येयम्। यद्यपि कदाचित् एवं भवति तत्र एतत् अवधेयम्। भासंज्ञा कदा भविष्यति यादिषु और अजादिषु और कप प्रत्ययावधि और असर्वनाम स्थानेषु सर्वनाम स्थान से भिन्न। अस्तु तावत् विश्वपा इति तृतीयान्तं जातम्। अनेनैव प्रकारेण विश्वपाभ्यां तो विश्वपा अस्ति तृतीया द्विवचन विवक्षायां चतुर्थी द्विवचन विवक्षायां पंचमी द्विवचन विवक्षायां सर्वत्रैव भ्याम् आगमिष्यति। तो विश्वपाभ्याम् अस्ति अत्र किमपि न करणीयम्। यतोहि अत्र अजादि नास्ति अत्र भासंज्ञाया प्राप्ति एव नास्ति। अतः सामान्यतया एव विश्वपाभ्याम् इति भविष्यति। अनन्तरम् एवमेव संखद्मादयः। तो अत्र विश्वपा शब्दस्य रूपाणि कथं भविष्यन्ति इति चिन्तनीयम्। विश्वपाः विश्वपौ विश्वपाः विश्वपां विश्वपौ विश्वपः विश्वपा विश्वपाभ्यां विश्वपाभिः विश्वपे। अत्र भासंज्ञा भविष्यति विश्वपाभ्यां विश्वपाभ्यः विश्वपः। अत्रापि भासंज्ञा अस्ति विश्वपाभ्यां विश्वपाभ्यः विश्वपः विश्वपोः विश्वपाम्। अत्र सर्वत्रैव भासंज्ञा अस्ति षष्ठी एकवचने द्विवचने बहुवचने एवमेव सप्तमी एकवचनेपि भासंज्ञा भविष्यति विश्वपी
और विश्वपोः अत्रापि विसर्गा संज्ञा और विश्वपासु अनेन प्रकारेण संखतमादयः एवमपि रूपाणि भविष्यन्ति। अत्र एवं चिन्तनीयम् अत्र धातोः किमर्थं पठितम्। आतो धातोः आकारान्तो यो धातुः तदन्तस्य भस्य अंगस्य लोपः आकारान्तजो धातु तदन्तजो प्रकृति तदन्तजो शब्द वो हो गया विश्वपा आकारांत धातु पा तदंत विश्वपा उसके अंग का लोप होता है। और अंग कौन सा हो तो अलोन्त्यस्य अंतिम अंग का ही लोप होगा, अंतिम वर्ण का लोप होगा। अतः बोले धातु किमर्थम अत्र धातुः पाठः किमर्थम इति किमर्थम पठितम तो अत्र उच्यते धातु किमिति धातु के आकार का लोप होता है इति किमर्थम। तो अव्युत्पन्न प्रातिपदिक है ये, इसलिए यहां पर किम है हा हा अत्र अत्र उत्तर रूपेण दीयते तत्र हा हा इति अस्ति। गंधर्व विशेष शब्द के आकार का लोप ना हो, यहाँ हा का लोप अपेक्षित नहीं है। यह अव्युत्पन्न प्रातिपदिक है। हा हा अव्युत्पन्न है, व्युत्पन्न नहीं है। यथे विश्वम पातीति विश्वपात तद्वद नास्ति अत्र। निर्गतः जरा यस्मात् तद्वद नास्ति अत्र। तो अत्र किमर्थम तो अत्र उच्यते तो गंधर्व विशेष हा हा हु गंधर्व विशेषे पठितम तो हाहान इति रूप सिद्धि भवति। तो इस हाहा के शब्द के आकार का लोप ना हो, यह अव्युत्पन्न प्रातिपदिक है, किसी धातु से प्रत्यय जोड़ने से नहीं बना है। अतः धातु इति उक्ते हाहान अत्र अस्य सूत्रस्य प्रवृत्तिः न भविष्यति। हाहान यदस्ति तद् भिन्नं भविष्यति। धातु धातु संबंधी या आ तस्यैव लोपः भविष्यति अन्यस्य न। अतः हाहान हाहा इति रूपाणि सिद्ध्यन्ति तत्र यानि अभीष्टानि रूपाणि ततः भविष्यन्ति। अतः हाहा अस इस दिशा में हाहा अस द्वितीय बहुवचन में सस अनुबंध लोप अस तो हाहा अस अत्र आतो धातो इति सूत्रेण तथा न भवेत् यतो हि धातु संबंधी यः अस्ति तस्यैव आकारस्य लोपः भविष्यति अन्यस्य न। अनेनैव प्रकारेण हाहा तत्रापि सर्वत्र भविष्यति। अग्रे आगच्छति हरिः। इदानीम् आगच्छामः हरिं स्मरामः। हरिः हरि हरयः। तो हरि शब्दस्य किमस्ति हरि शब्दस्य प्रातिपदिक संज्ञायां सत्यां तो हरिः भगवान् विष्णुः। तत्र हरिः इति अस्ति तो हरिः हरि तो अत्र एवं चिन्तनीयमस्ति हरि शब्दस्य प्रातिपदिक संज्ञायां प्रथमा एकवचन विवक्षायां सु ऋत्वे विसर्गे हरिः इति भवति। परं हरि हरिः हरि इत्यत्र कथं तो अत्र किं भविष्यति हरि शब्दस्य प्रातिपदिक संज्ञायां प्रथमा द्विवचन विवक्षायां हरि औ हरि हरि औ एक शेषे कृते हरि औ अत्र प्रथमयोः पूर्वसवर्ण इति सूत्रेण पूर्वसवर्ण दीर्घे तो पूर्ववर्णी अस्ति पूर्वमस्ति वर्णः इकारः तस्यैव दीर्घत्वं भविष्यति ओकारस्य औ इति विभक्ते स्थाने। अतः तत्र दीर्घे कृते हरि इति रूपं सिद्ध्यति। अनेनैव प्रकारेण हरयः इति कथं हरयः हरि शब्दम् अस्ति हरि शब्दः तस्मात् प्रातिपदिक संज्ञा प्रभावात् प्रथमा बहुवचन विवक्षायां हरि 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 जस् अनुबंध लोपे हरि अस् इति जातम्। अत्र सूत्रम् आगच्छति जसि च किं सूत्रं जसि च जसि ह्रस्वान्तस्य अंगस्य गुणः कदा जसि परतः जसि इति सप्तम्यन्तं च इति अव्ययपदं तो जसि च ह्रस्वान्त अंगस्ति हरि ह्रस्वान्तम् अस्ति हरि तस्य अंगः कः यस्मात् प्रत्यय विधिस् तदादि प्रत्ययिंगम
तो यस्मा तो तस्य अंग संज्ञा भवति हरि इत्यस्य, तो उसके अंग को गुण हो, तो अंग को गुण किसको, ई को गुण हो, इकार से स्थाने गुणे कृते, तो हरे अस इति अस्ति, हरे अस, तो हरे अस इति जसि चैत्यनेन गुणे कृते सति हरे अस इति जातम्। तो हरे अस इत्यत्र एचो एवायावा इति सूत्रेण एकार स्थाने अयादेशे कृते हरयस्, हरय अस् य यकारान्तं भवति, यान्तवान्त आदेशाः सन्ति, अतः अस् इत्यस्य अकारः अत्र वर्णसम्मेलने अकारेण सह वर्णसम्मेलने कृते सति हरयस् सस्य ऋत्वे विसर्गे हरयः। इदानीं किं, हे हरे संबोधने आगच्छामः। तो हरि शब्दात् संबोधन एक विवक्षा प्रथमा एकवचन विवक्षायां सु इत्यस्य संबुद्धि संज्ञायां सत्यां, तो सु इत्यस्य संबुद्धि संज्ञायां सत्यां किं भविष्यति, तो हरे इत्यत्र ह्रस्वस्य गुणः इति सूत्रम् आगच्छति। ह्रस्वस्य गुणः संबुद्धौ, संबुद्धि संज्ञा सकारस्य कृता सु इत्यस्य संबोधन संबुद्धि संज्ञायां सत्यां, तो हरि सु इति अस्ति, अनुबंध लोपे हरि सा इति अस्ति, तो हरि इत्यत्र सूत्रम् आगच्छति ह्रस्वस्य गुणः संबुद्धौ, ह्रस्वस्य गुणः संबुद्धौ, ह्रस्वस्य इति षष्ठ्यन्तं, गुणः इति प्रथमान्तं, तो संबुद्धौ संबुद्धि परे रहते ह्रस्वांत अंग को गुण होगा, ह्रस्वांत अंग से गुणः भविष्यति, तर्हि हे हरि अस्ति और संबुद्धि निमित्तक संबुद्धि संज्ञकः सकारः अस्ति, तो हे हरि सा इति अस्ति गुणे कृते, तो हे हरे सा इति जातम्, हे हरे स इति जातम्, तो हे हरे स इति कृते एङ् संबुद्धे इत्यनेन सकारस्य लोपे कृते, एङ् संबुद्धे ह्रस्वांत होने से अत्र संबुद्धि के परे होने से गुण एकार तो हो गया, अनंतरम अत्र संबुद्धि सकारस्य लोपे कृते हे हरे इति सिद्ध्यति, अनेनैव प्रकारेण हे हरि हे हरयः इति रूपसिद्धि पूर्वानुरूपमेव भविष्यति। तो हरिम इति प्रथम द्वितीया विभक्तौ एकवचने अम् इति आगच्छति, हरि अम्, अत्र अमि पूर्वः इति पूर्वरूपे कृते हरिम इति सिद्ध्यति, हरि पूर्वदेव, तत्र किं भविष्यति, प्रथमयो पूर्वसवर्ण इति सूत्रेण पूर्वसवर्ण दीर्घे कृते हरि, हरीन्, हरि शब्दात् प्रातिपदिकात् द्वितीया बहुवचन विवक्षायां सस् अनुबंध लोपे हरि अस्, अत्रापि किं भविष्यति, प्रथमयोः पूर्व किमस्ति तत्र हरीन् इति अस्माभिः सिद्धं तत्र भविष्यति, तत्र किं भविष्यति, प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्ण दीर्घे कृते हरीस् सकारस्य तस्मात् शसोनः पुंसि इति सूत्रेण सस्य नकारे कृते हरीन् इति रूपं सिद्ध्यति। अनेनैव प्रकारेण अग्रे अस्माकं किमस्ति, तत्र सूत्रम् आगच्छति शेषोघ्यशसि, शेषोघ्यसखि, शेषोघ्यसखि, शेषः इति प्रथमान्तं, घी इति प्रथमान्तं, असखि इति प्रथमान्तं, न सखि इति असखि, तो शेष इति स्पष्टार्थम्। ह्रस्वौ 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 याविदुतौ तदन्तं सखिवर्जं घीसंज्ञं, तो ह्रस्वौ यावत् ईदूतौ, इतु उतौ, ह्रस्वांत जो इकार और उकार, ह्रस्व जो इकार और उकार वो हों जिसके अंत में, तो ह्रस्वांतम हरि अस्ति, इत उत है ना, इत उत इति अस्ति, तो ह्रस्वांतम
किमस्ति ह्रस्वांत जो इकार, ह्रस्व इकारांत, ह्रस्व उकारांत या ह्रस्व ई और ह्रस्व उ, ऐसे ह्रस्व ई और उ जो हों अंत में जिसके, ऐसा जो प्रकृति, तो हरि ह्रस्व इकारांत हो गई, तो तदंतम तो हरि को, लेकिन वो सखी भिन्न हो, सखी शब्द से भिन्न हो, ऐसे उस इकारांत और उकारांत की घी संज्ञा होती है। शेषोघ्य सखी अनेन किम भवति घी संज्ञा विधायक, घी संज्ञा विधायकम सूत्रम। ह्रस्व इकारांत जो शब्द, ह्रस्व उकारांत जो शब्द, उस शब्द की घी संज्ञा होती है, सखी से भिन्न, सखी की नहीं होती है। एतत् अनेन सूत्रेण विधानं क्रियते। आंगो नास्त्रियाम, तो अत्र सामान्यमेव अस्ति, तो हरि शब्दस्य घी संज्ञा भविष्यति, इकारान्तम् अस्ति, सखी वर्जम् अस्ति। आंगो नास्त्रियाम अनेन सूत्रेण, आंगः इति किमस्ति, षष्ठ्यन्तम्, न इति लुप्त प्रथमान्तम्, न स्त्री अस्त्री तस्याम अस्त्रियाम इति सप्तम्यन्तम्, न स्त्री इति अस्त्री और तस्याम अस्त्रियाम इति सप्तम्यन्तम् पदम्। अतः अस्य अर्थः जातः किम घे परस्य आंगो न स्यात् अस्त्रियाम, घी से परे जो आंग, अर्थात घी संज्ञक शब्द से परे जो आंग, अर्थात आंगिति टा संज्ञा, आंग किम टा, टा इत्यस्य आंग संज्ञा भवति, टा इति आंग नाम्ना भी अपि ज्ञायते। तर्हि घी से परे जो आंग, उसको न स्यात् अस्त्रियाम, तस्य आंग इति स्थाने, आ इति स्थाने न आदेशः भवति। अस्त्रियाम स्त्रीलिंगे सति न भवति, अर्थात स्त्रीभिन्ने स्त्रीलिंगे एषः आदेशः न भवति, स्त्रीभिन्ने एव भवति, अर्थात पुंसी अस्ति हरि, अतः हरि शब्दात् प्रातिपदिकात् किं भवति, तृतीया एकवचन विवक्षायां टा अनुबंध लोपे हरि आ इति अस्ति। तो हरि इत्यस्य शेषोघ्य सखी इति सूत्रेण घी संज्ञा कृते, घी संज्ञा, यतो हि ह्रस्व इकारान्तं हरि शब्दम् अस्ति, सखी भिन्नम् अपि अस्ति, अतः अस्य घी संज्ञायां सत्याम् आंगो नास्त्रियाम इति सूत्रेण घी संज्ञक से परे जो आंग, तो तस्य स्थाने न आदेशः भवति, तर्हि आंगो न अस्त्रियाम, स्त्री से भिन्नमपि अस्ति, अतः टा इति टा संबंधी आ तस्य स्थाने न कृते हरि न इति जाते, तत्र किं भविष्यति, अट्कुप्वांग नुम व्यवायेपि, अट्कुप्वांग नुम व्यवायेपि, अट कवर्ग पवर्ग आंग नुम, तो रेप और सकार से परे जो ना, उसको ना होता है सामान्यतया, तो रेप सकारात् परम यह नकारः, तस्य स्थाने किं भविष्यति, णकारः भविष्यति। तो अत्र रेफ अस्ति, हकारोत्तरकारोत्तरवर्ती रेफः अस्ति, ततः परम इकारः आगच्छति मध्ये, तो अट इति प्रत्याहारीय वर्णानां तत्र मध्ये यदि तत्र व्यवायः भवति तदपि नकारस्य स्थाने नकारादेशो भवति समानपदे, तत्र नकारे कृते हरिणा इति रूपं सिद्ध्यति। अनेनैव प्रकारेण हरिभ्यां, हरि शब्दात् वचन विवक्षायां भ्याम हरि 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 हरिभ्यां एक से कृते हरिभ्याम् अनन्तरं सामान्यमेव हरिभ्यां मेलनं करोतु, सामान्यमेव अस्ति, नास्ति कठिना प्रक्रिया, परमस्माकं तथा स्वाध्यायः अपेक्षते। वयमपि यदा स्वाध्यायात् दूरे भवामः चेत् विस्मृति कथं याति, यतो हि उक्तमपि न, शास्त्र सुचिंतित पुनि पुनि, शास्त्र सुचिंतित पुनि पुनि देखिए, भूप सुसेवित बस नहीं लेखिए, अनेन प्रकारेण अभ्यासः तत्र अपेक्षते। इदानीं हरि शब्दात् प्रातिपदिकात् तृतीया बहुवचन विवक्षायां भिस् हरिभिस् सस्य ऋत्वे विसर्गे हरिभिः सामान्यमेव अस्ति। इदानीम् आगतं
हरये हरिशब्दात् प्रातिपदिकात् चतुर्थी एकवचने ङे हरि ङे इति अस्ति। तो घेर्ङिति हरि ङे इति अस्ति। अनुबन्धलोपे हरि ए किमस्ति? अनुबन्धलोपे लशक्व तद्धिते इत्यनेन तस्य संज्ञायां तस्य लोपः इति सूत्रेण लोपे कृते तो हरि ए इति अवशिष्यते। घेर्ङिति हरि शब्दस्य तत्र शेषोऽघ्यशकी इत्यनेन घी संज्ञा भवति एव। घी संज्ञकम् अस्ति, अतः घी संज्ञकस्य ङिति सुपि गुणः घेर्ङिति सूत्रम् आगच्छति। घेः इति षष्ट्यन्तं, ङिति इति सप्तम्यन्तं, घेः इति षष्ट्यन्तं सप्तम्यन्तं सूत्रं घेर्ङिति। घी संज्ञकस्य घी संज्ञकं किमस्ति? हरि इति पदशब्दम् अस्ति। हरि इति शब्दः घी संज्ञक शब्दः। तो ङिति परतः ङे इत्यस्य तत्र ङिद् विभक्ति अस्ति, अतः ङिति सुपि परतः ङे एति अस्ति न, तथा सुप् अस्ति, यः ङित् अस्ति, ङित्वम् अस्ति तत्र एकारे, अतः तस्मात् पूर्वं यः तस्य गुणः भवति। तो हरि इत्यत्र अङ्गस्य सम्बन्धी यः एकारः तस्य गुणे कृते हरे ए इति अस्ति। एचो अयवायाव इति सूत्रेण अयादेशे कृते हरय ए यान्तादेशः अस्ति। आय साक्षादेव मिलिता हरये इति रूपं सिद्धम्। तत्र अय इति कृते तो हरये अस्ति एव। यकार सम्मेलने यकार एकार सम्मेलने अत्र रेफ अकार सम्मेलने हरये इति रूपं सिद्धं। तथैव हरिभ्यः इदानीम् आगच्छति हरेः इति रूपं। हरेः पंचमी एकवचने और षष्ठी एकवचने। तो हरि शब्दात् प्रातिपदिकात् पंचमी एकवचन विवक्षायां ङसि और षष्ठी एकवचन विवक्षायां ङस्। अनुबंध लोपे तत्र अस् उभयत्र अस् एव शिष्यते। तो हरि अस्। तो हरि अस् अत्र किं भविष्यति? हरि इत्यस्य शेषोऽघ्य सखी इति सूत्रेण घी संज्ञा अस्ति एव। घी संज्ञकम् अस्ति। अत्र सूत्रम् आगच्छति ङसि ङसोश्च। तो ङसि ङसोश्च एङ्गो ङसि ङसो रति पूर्वमेकादेशः। यद्यपि तत्र पूर्वं किं भविष्यति? अत्र घेर्ङिति अस्ति एव। ङित् प्रत्यय परतः सुपि ङिति परतः गुणः भविष्यति अत्र। तो हरि घेर्ङिति इति सूत्रेण हरि अस् इत्यत्र उभयत्र गुणे कृते तो हरे अस् इति अस्ति। अतः परं सूत्रम् आगच्छति ङसि ङसोश्च। तो ङसि ङश्च ङसि ङसोः, ङसि ङसिश्च ङश्च इति ङसि ङसौ इतरेतरद्वन्द्वः, तयोः ङसि ङसोः। तो एङ्गो ङसि ङसो रति पूर्व रूपम एकादेशः। तो एङन्त से परे जो ङसि और ङस का आकार, ङसि ङस संबंधी जो आकार, उसको पूर्व रूप में एकादेश स्यात्, उसको पूर्व रूप एकादेश होगा। तो हरे अस् अस्ति अकारस्य तत्र ङसि ङसोश्च इति सूत्रेण ङसि ङसोश्च इति सूत्रेण तत्र पूर्व रूप एकादेशे कृते किं भविष्यति? तत्र एंग ए और ओ से ङसि और ङस का आकार परे रहते पूर्व रूप एकादेश होता है। तो आकार को पूर्व की तरह पूर्ववत आदेश हो जाएगा, पूर्ववत हो जाएगा। तो आ की तरह ए की तरह ही हो जाएगा। तो हरेश सस्य ऋत्वे विसर्गे हरेः अनेन प्रकारेण पंचमी एकवचने हरेः, षष्ठी एकवचने हरेः और हरयोः हरि ओस् इति अस्ति। हरि ओस् इति अस्ति। अत्र किं भविष्यति? हरि शब्दात् प्रातिपदिकात् षष्ठी द्विवचने ओस् इति आगते हरि ओस्। अत्र किं भविष्यति? हरि ओस् इत्यत्र किं भविष्यति? अत्र तो हरि ओस् साक्षादेव अस्ति, अतः इको यणचि सूत्रेण किं भविष्यति? तत्र यणि कृते हर्योस् तस्य ऋत्वे विसर्गे हरयोः इति रूपं भविष्यति।
अत्र हर्योः इति रूपम् उभयत्र षष्ठी द्विवचने और सप्तमी द्विवचने। हरीणाम, हरि शब्दात् प्रातिपदिकात् षष्ठी बहुवचने। आम इति विभक्तौ हरि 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 आम स्वरूपाणाम एक शेषे विभक्तौ इति सूत्रेण एक शेषे कृते तत्र किं भविष्यति? तो हरि आम, तत्र हरि आम इति स्थितौ तो ह्रस्वंत अंग है, तत्र हरि इति ह्रस्वान्तमस्ति, अतः तत्र किं भविष्यति? नुटागमः भविष्यति। नुटागमः भविष्यति। तो नुटागमे कृते अनुबंध लोपे कृते किं भविष्यति? हरि न आम नाम इति मिश्रणं भवतु, हरि नाम। अत्र किं भविष्यति? नामी परतः नाम इति सूत्रेण दीर्घे कृते हरि नाम, अट्कुप्वाङ् नुम्बवायपि इति सूत्रेण णत्वे कृते हरीणाम इति सिद्ध्यति। हरीणाम। अनेनैव प्रकारेण अच्छघेः इति सूत्रम् आगच्छति। इदानीम् अस्माभिः रूपसिद्धिः करणीया हरौ सप्तमी एकवचने। तो हरि शब्दात् प्रातिपदिकात् सप्तम एकवचन विवक्षायां ङि, तो हरि ङि अस्ति। अनुबन्ध लोपे हरि इ इति अस्ति। हरि इ इति अस्ति। तत्र किं भवति? तो इदुभ्यां परस्य उत्तरस्य ङेः औ घेरच्च, अत्र किं भविष्यति? तो इत सूत्रम् आगच्छति अच्च घेः। अच इति प्रथमान्तं, च इति अव्ययपदं, घेः इति षष्ठ्यन्तं। तो अत च घेः, अच्च घेः। इदुभ्याम इकारांत उकारांत से परे जो ङी, उस ङी को औत, ङेः औत, ङी संबंधी जो भी है उस ङी को औत इति आदेशा भवति घेः घी संज्ञक को, और वो भी अच्च। तत्र किं भवति? तो अच्च घेः। तत्र किं भवति? अच्च घेः। ह्रस्व इकार और उकार से परे ङी को औत और घी संज्ञक अंग को अकार आदेश होता है। घी संज्ञक अंग को अकार आदेश होता है। तो अनेन द्विविधम क्रियते। तत्र हरि औ हरि ङि अस्ति। तो हरि ङि इति सब इत्यत्र इति अवस्थायां किं भवति? घेर्ङिति इति सूत्रेण, अर्थात् पूर्वं तो अस्य शेषोऽभ्यसक इति सूत्रेण घी संज्ञायां सत्यां तो हरि ङि इति अस्ति। तत्र घेर्ङिति इति सूत्रेण गुणे कृते, घेर्ङिति इति सूत्रेण गुणे कृते, यतो हि ङित् प्रत्ययः अस्ति, ङित् अस्ति, अतः ततः पूर्वं सामान्यतः ङिति परतः गुणः भविष्यति घेर्ङिति इति सूत्रेण गुणे कृते। तो गुणे इत्यनेन सूत्रेण घेर्ङिति ङित् अस्ति, सामान्यतया एव गुण प्राप्ति अस्ति अत्र। तो गुण प्राप्तिः अस्ति, तत्र किं भविष्यति? तं सूत्रं प्रबाध्य किम् आगच्छति? सूत्रम् अच्छघेः। सूत्रम् आगच्छति अच्छघेः। अत्र किं भवति? इदुभ्याम इकार उकार से परे जो ङे उसको औत और इस घी संज्ञक के अंग को अकारांत आदेश। तो घी संज्ञक जो अंग है, गुण तो घेर्ङिति को तो बांध लिया इसने। घेर्ङिति सूत्रेण गुणे तत्र अभावे तं प्रबाध्य सूत्रम् आगच्छति अच्छघेः। तर्हि हरि इत्यस्य इकारान्तं यदस्ति न, घी संज्ञकं पदं हरि अस्ति, अस्य अकारान्तादेशः। अत्र अन्तिमः वर्णः या इ, तत् स्थाने अकारे कृते तो हर। अत्र ङि इत्यस्य औत् आदेशे कृते, ङि इत्यस्य स्थाने औत् आदेशे कृते तो हर औ इति जाते। हर औ इति अवस्थायां तो किं भविष्यति? तत्र वृद्धि एकादेशः भविष्यति। तत्र सामान्यतया हर औ इति अस्ति एव, तो हरौ इति रूपं सिद्ध्यति। हरि औ, हरि शब्द अस्ति, तथा सप्तमी एकवचने ङि आगच्छति,
तो ङी अस्ति अनुबन्धलोपे कृते हरि इ इति अस्ति तत्र किम् अस्ति घेर्ङिति तत्र शेषोज्ञसखीति सूत्रेण घी संज्ञा अस्ति एव हरि घी संज्ञायां सत्यां घेर्ङिति ङित् प्रत्यय परता गुणे प्राप्ते तं प्रबाद्य अच्छगे आगच्छति अनेन किं क्रियते तत्र यः ङी सम्बन्धी इकारः तत् स्थाने औ इति आदेशे अथ च ङी घी संज्ञकं यत् अस्ति तदन्तं सः अकारान्तं ङेः औत् और घेः अच्च घी संज्ञक जो पद है घी संज्ञक जो शब्द है उसको अकारांत करने से हरि की जगह हर बना दिया हर औ इति स्थित हर औ इति दशायां वृद्धि रेचिति सूत्रेण वृद्धि तो हरौ इति रूपं सिद्ध्यति अनेनैव प्रकारेण हरिषु हरि शब्दात् प्रातिपदिकात् सप्तमी बहुवचन विवक्षायां सु हरि सु आदेश प्रत्ययो इत्यनेन मूर्ध्न्यादेशे कृते हरिषु इति रूपं सिद्ध्यति अनेनैव प्रकारेण कव्यादयः इति रूपाणि भविष्यन्ति सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति शांति शांतिः अत्र समागतानां सर्वेषां विदुषां छात्राणां हार्दं स्वागतं यतो हि अस्माकं एष प्रकल्पः शास्त्राभ्यासार्थं मूलशास्त्रसंरक्षणार्थम् अनेनैव सर्वे ये आगताः तेषां हार्दम् अभिनन्दनं सर्वेभ्यो नमो नमः।